हरिः ओम्। अथ श्रीमद्भागवते महापुराणे दशमस्कन्धे उत्तरार्धे एकषष्टितमोऽध्यायः। श्रीशुक उवाच। एकैकशास्ता कृष्णस्य पुत्रान् दशदशाबलाः अजीजनन् नवमान् पितुः सर्वात्मसम्पदः। गृहादनपगं वीक्ष्य राजपुत्रोच्युतं स्थितं प्रेष्ठं न्यमंसतं संस्वं न तत्त्वविदश्रियः। चार्वब्जकोशवदनायत बाहुनेत्र सप्रेमहार सवीक्षितवल्गुजल्पैः सम्मोहिता भगवतो न मनो विजेतुं स्वैर्विभ्रमैः समशकन् वनिता विभुम्नः। स्मायावलोक लवदर्शित भावहारी भ्रूमण्डलप्रहित सौरत मन्त्रशौण्डैः पत्न्यस्तु षोडश सहस्रमनङ्गबाणैर्यस्येन्द्रियं विमथितुं कर्णैर्न शेकुः। इत्थं रमापतिमवाप्य पतिं स्त्रियस्ता ब्रह्मादयोऽपि न विदुः पदवीं यदीयां। भेजुर्मुदा विरतमेदित यानुराग हासावलोकनवसङ्ग मलालसाद्यम्। प्रत्युद्गमासनवरार्हणपादशौच ताम्बूलविश्रमण वीजनगन्धमाल्यैः केशप्रसारशयन स्नपनोपहार्यैर्दासीशता अपि विभोर्विदधुस्म दास्यम्। तासां या दशपुत्राणां कृष्णस्त्रीणां पुरोदिताः अष्टौ महिष्यस्तत्पुत्रान् प्रद्युम्नादीन् गृणामि ते। चारुदेष्णः सुदेष्णश्च चारुदेहश्च वीर्यवान् सुचारुचारुगुप्तश्च भद्रश्चारुस्तथा परः। चारुचन्द्रो विचारुश्च चारुश्च दशमो हरेः। प्रद्युम्न प्रमुखा जाता रुक्मिण्यां नावमाः पितुः। भानुस्सुभानुस्वर्भानुः प्रभानुर्भानुमांस्तथा चन्द्रभानुर्बृहद्भानुरतिभानुस्तथाष्टमः। श्रीभानुप्रतिभानुश्च सत्यभामात्मजादश। साम्बः सुमित्रः पुरुजित् क्षतजिच्च सहस्रजित्। विजयश्चित्रकेतुश्च वसुमान् द्रविडः क्रतुः। जाम्बवत्याः सुता ये ते सम्बाद्याः पितृसम्मताः। वीरश्चन्द्रोऽश्वसेनश्च चित्रगुर्वेगवान् वृषः। आमः शङ्कुर्वसु श्रीमान् कुन्तीर्नाग्नजिते स्तुताः। श्रुतः कविर्वृषो वीरः सुबाहुर्भद्र एकलः। शान्तिर्दर्शः पूर्णमासः कालिन्द्याः सोमकोवरः। प्रघोषो गात्रवान् सिंहो बलः प्रबल ऊर्ध्वगः। माद्र्याः पुत्रा महाशक्तिः सह ओजो पराजितः। धृको हर्षो नीलो गृध्रो वर्धनोन्नाद एव च। महाशः पवनो वह्निर्मित्रविन्दात्मजाक्षुधिः। सङ्ग्रामजित् बृहत्सेनः शूरप्रहरणो रिजित्। जयः सुभद्रो भद्राया
वाम आयुष्ट सत्यकः दीप्तिमांस्ताम्रतप्ताद्या रोहिण्यास्तनया हरेः प्रद्युम्नाच्चानिरुद्धो भूत् रुक्मवत्यां महाबलः पुत्र्यां तु रुक्मिणो राजन् नाम्ना भोजकटे पुरे एतेषां पुत्रपौत्राश्च बभूवुः कोटिशो नृप मातरः कृष्णजातानां सहस्राणि च षोडश राजोवाच कथं रुक्म्यारिपुत्राय प्रादाद्दुहितरं युधि कृष्णेन परिभूतस्तं हन्तुं रन्ध्रं प्रतीक्षते एतदाख्याहि मे विद्वन् द्विषोर्वैवाहिकं मिथः अनागतमतीतं च वर्तमानमतीन्द्रियं विप्रकृष्टं व्यवहितं सम्यक् पश्यन्ति योगिनः ऋतस्वयंवरे साक्षात् अनङ्गोऽङ्गयुतस्तया राज्ञः समेतान् निर्जित्य जहारैकरथो युधि यद्यप्यनुस्मरन् वैरं रुक्मी कृष्णावमानितः व्यतरद् भागिनेयाय सुतां कुर्वन् स्वसुप्रियं रुक्मिण्यास्तनयां राजन् कृतवर्म सुतो बली उपयेमे विशालाक्षीं कन्यां चारुमतीं किल दौहित्रायानिरुद्धाय पौत्रीं रुक्म्य ददाद्धरेः रोचनां बद्धवैरोऽपि स्वसुप्रियचिकीर्षया जानन्न धर्मं तद्यौनं स्नेहपाशानुबन्धनः तस्मिन्नभ्युदये राजन् रुक्मिणी रामकेशवौ पुरं भोजकटं जग्मुः साम्बप्रद्युम्नकादया तस्मिन्निवृत्त उद्वाहे कालिङ्गप्रमुखा नृपाः दृप्तास्ते रुक्मिणं प्रोचुर्बलमक्षैर्विनिर्जय अनक्षज्ञो ह्ययं राजन्नपि तद्व्यसनं महत् इत्युक्तो बलमाहूय तेनाक्षैरुक्म्यदीव्यत शतं सहस्रम् अयुतं रामस्तत्राददे पणम् तं तु रुक्म्यजयत्तत्र कौलिङ्गः प्रहसद्बलम् तं तु रुक्म्यजयत्तत्र कालिङ्गः प्रहसद्बलम् दन्तान् सन्दर्शयन्नुच्चैर्नामृष्यत्तद्धलायुधा ततो लक्ष्मं रुक्म्य गृह्णाद् ग्लहं तत्राजयद्बलः जितवानहमित्याह रुक्मी कैतवमाश्रितः मन्युना क्षुभितः श्रीमान् समुद्र इव पर्वणि जात्यारुणाक्षोतिरुषा न्यर्बुदं ग्लहमाददे तं चापि जितवान् रामो धर्मेण छलमाश्रितः रुक्मी जितं मयात्रे मे वदन्तु प्राश्निका इति तदा ब्रवीन्नभो वाणी बलेनैव जितोग्लः धर्मतो वचनेनैव रुक्मी वदति वै मृषा तामनादृत्य वैदर्भो दुष्टराजन्यचोदितः संकर्षणं परिहसन् बभाषे कालचोदितः नैवाक्षको विदायूयं गोपाला वनगोचराः अक्षैर्दिव्यन्ति राजानो बाणैश्च न भवादृशाः रुक्मिणैवमधिक्षिप्तो राजभिश्चोपहासितः क्रुद्धः परिघमुद्यम्य जग्ने तं नृम्ण संसदि कलिङ्गराजं तरसा गृहीत्वा दशमे पदे दन्तानपातयत् क्रुद्धो यो हसद्
विवृतैर्द्विजैः अन्ये निर्भिन्नबाहुरु शिरसो रुधिरोक्षिताः राजानो दुद्रुवुर्भीता बलेन परिकार्दिताः निहते रुक्मिणी श्याले नाब्रवीत् साध्वसाधु वा रुक्मिणी वलयो राजन् स्नेहभंग भयाद्धरिः ततो निरुद्धं सह सूर्ययावरम् रथं समारोप्य ययुः कुशस्थलीं रामादयो भोजकटाद्दशार्हाः सिद्धाखिलार्था मधुसूदनाश्रयाः। हरिः ओम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे अनिरुद्धविवाहे रुक्मिवधो नाम 61तमोऽध्यायः। श्रीकृष्णार्पणमस्तु।